अथ श्री सूर्याष्टकम्। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्माधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यश्च महाशूरं ब्रह्मा विष्णु महेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। ब्रह्मितं तेजः पुञ्जीचिं वायुराकाशमेव च प्रभुत्वं सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। बन्धूकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं लोककर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगतां नाथं ज्ञानप्रकाशमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम्। अपुत्रो लभते पुत्रं दारिद्रो धनवान् भवेत्। अमीशं मधुपानं च यः करोति रविर्दिने। सप्तजन्म भवेत्रोगी जन्म जन्म दरिद्रता। स्त्रीतैलमधुमांसानि ये त्यजन्ति रविर्दिने नव्यादिशोकदारिद्र्यं सूर्यलोकं च गच्छति। श्री सूर्याष्टकम्। ॐ तत्सत्। श्री सूर्यार्पणमस्तु। अथ श्री नवग्रहस्तोत्रम्। ॐ जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ दधिशङ्खतुषाराभं क्षीणोदर्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणम्। ॐ धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। ॐ प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। ॐ देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ॐ पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारीनृपाणां च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजाः पीडास्तस्कराग्निसमुद्भवः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। श्रीव्यासविरचितं नवग्रहस्तोत्रम्। ॐ तत्सत्। श्रीनवग्रहार्पणमस्तु। अथ सूर्यद्वादशनाम स्तोत्रम्। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं च सहस्रांशुः षष्ठं त्रैलोक्यलोचनः सप्तमं हरिदश्वश्च अष्टमं च विभावसुः नवमं दिनकरः प्रोक्तो दशमं द्वादशात्मकः एकादशं त्रयोमूर्तिः द्वादशं सूर्य एव च द्वादशैतानि नामानि प्रातःकाले पठेन्नरः दुःस्वप्नः नाशनं सद्य सर्वसिद्धिः प्रजायते। अथ श्री रामरक्षास्तोत्रम्।
अस्य श्री रामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्री सीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमद्हनुमान्कीलकं श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्रजपे विनियोगः। अथ ध्यानम् ध्यायेदाजानबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासो वसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीतामुखकमलमिलल्लोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुरुजटामण्डनं रामचन्द्रं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं सासीतूणधनुर्बाणपाणिं नक्तञ्चरान्तकं स्वलीलया जगत्त्रात्तुम् आविर्भूतम् अजं विभुं रामरक्षां पठेत् प्राज्ञः प्रापग्निं सर्वकामदाम्। अथ कवचम् शिरो मे राघवः पातु भालं दशरथात्मजः कौसल्येयो दृशो पातु विश्वामित्रप्रियः श्रुति घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वं विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्न्यजित् मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः गुह्यं जितेन्द्रियः पातु पृष्ठः पातु रघुत्तमः वक्षः पातु कबन्धारिः स्तनौ गीर्वाणवन्दितः पार्श्वो कुलपतिः पातु कुक्षिमिक्ष्वाकुनन्दनः सुग्रीवेशः कटी पातु शक्तिनी हनुमत्प्रभुः ऊरू रघुत्तमः पातु रक्षः कुलविनाशकृत् जानुनी सेतुकृत् पातु जङ्घे दशमुखान्तकः पादौ विभीषणस्त्रीदः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षां यः सुकृतिं पठेत् सः चिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योम चारिणश्छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति जगजैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत्तस्य करस्थः सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताग्नः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने रामरक्षामिमां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुद्धकौशिकः आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमान् सनः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चिरकृष्णाजिनाम्बरौ फलमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्येतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षः कूलनिहन्तारौ त्रायेतां नो रघुत्तमौ आत्तसज्जधनुषा विशुस्पृशौ अक्षयाशूगनिषङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणौ अग्रतः पथि सदैव गच्छतां सन्नद्धः कवची खड्गी चापबाणधरो युवा यच्छन्मनोरथोऽस्माकं रामः पातु स लक्ष्मणः रामो दाशरथी शूरो लक्ष्मणानुचरो बली
काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तवैद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् अप्रमेयपराक्रमः इत्येतानि जपन्नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः। भगवद्वसिष्ठ श्रीबूधकौशिकप्रणीतं वज्रपञ्जरं नाम श्रीरामकवचं सम्पूर्णम्। ॐ तत्सत् श्रीरामार्पणमस्तु। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि
तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि
तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि
तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्।